अपसरत अपसरत एषः चण्डाला आयाति। अपसर अपसर नायमपसरति वयमेव दूरतो यामः। अपसर अपसर अपसरतु कः देहः अहो आत्मा। यदि देहः अन्नमयः सर्वोऽपि देहश्चण्डालप्रायः। यद्यात्मा स हि सव्यव्यापि केवलो निष्क्रियश्च। ब्रूत कस्तावदपसरतु। ब्रह्मैवागमिदं जगच्छ सकलं चिन्मात्रविस्तारितम् सर्वं चैतदविद्यया त्रिगुणया शेषं मया कल्पितम् इत्यं यस्य दृढा मतिः सुखतरे नित्ये परे निर्मले चाण्डालोऽस्तु स द्विजोऽस्तु गुरुरित्येषा मनीषा मम।